मूकपञ्चशती मन्दस्मितशतकम् 21-30 सादृश्यं कलसाम्बुतिर्वगति यत् कामाक्षि मन्दस्मितं शोभामोष्ठरुचाम्बविद्रुमभव मेतत्पिताम्ब्रूमहे एकस्मादुदितं पुराखिलपपौ सर्वः पुराणः पुमान् एतन्मध्यसमुद्भवं रसयते माधुर्यरूपं रसम् उत्तुङ्गस्तनकुम्भशैलकटके विस्तारिकस्तूरिका पत्रश्रीजुषि चञ्चलास्मितरुचः कामाक्षि ते कोमलाः सन्त्यादीधिति रञ्जिता इव मुहुः सान्द्राधरज्योतिषा व्यालोलामलशारदा भ्रशकल व्यापारमातन्वते क्षीरं दूरत एव तिष्ठतु कथं वैमल्यमात्रादिदं मातस्ते सगपाठवीथिमयतां मन्दस्मितैर्मञ्जुलैः किं चेयं तु भिदास्ति दोहनवशाद् एकं तु सञ्जायते कामाक्षि स्वयमर्थितं प्रणमताम् अन्यत्तु तो दुह्यते कर्पूरैरमृतैर्जगज्जननि ते कामाक्षि चन्द्रातपैः मुक्ताहारगुणैर्मृणालवलयैर्मुक्तस्मितश्रीरियं श्रीकाञ्चीपुरनायिके समतया संस्तूयते सज्जनैः तत्तादृङ् मम तापशान्तिविधये किं देवि मन्दायते मध्ये कर्पितमञ्जुवाक्यलहरी माध्वीजरी शीतला मन्दारस्तबकायते जननि ते मन्दस्मितां चुच्छठा यस्यावर्धयितुं मुहुर्विकसनं कामाक्षि कामद्रुहः वल्गुर्वीक्षणविभ्रमव्यतिकरः वासं तमासायते बिम्बोष्टद्युतिपुञ्जरञ्जितरुचिः त्वन्मन्दहासच्छठा कल्याणं गिरिसार्वभौमतनये कल्लोलयत्वाशु मे फुल्लन्मल्लिपिनद्दहल्लकमयी मालेवयापेशला श्रीकाञ्चीश्वरि मारमर्दितुः पुरो मध्ये मुहुर्लम्भते बिभ्राणा शरदभ्रविभ्रमदशां विद्योतमानाप्यसौ कामाक्षि स्मितमञ्जरी किरति ते कारुण्यधारारसम् आश्चर्यं शिशिरीकरोति जगतीम् आलोक्य चैनामहो कामं केलति नीलकण्ठहृदयं कौतूहलान्दोलितम् प्रेङ्कत्प्रौढकटाक्षकुञ्जकुहरेषु अत्यच्छकुच्छायितं वक्त्रेन्दुच्चविसिन्धुवीचिनिचये फेन प्रतानायितं नैरन्तर्यविजृम्भितस्तनतटे
नैचोलपट्टायितं कालुष्ये कबलीकरोतु मम ते कामाक्षि मन्दस्मितम् पीयूषं तव मन्तरस्मितमिति व्यर्थैव सापि प्रथा कामाक्षि ध्रुवमीदृशं यति भवेद् एतद्गतं वा शिवे मन्दारस्य कथालवं न सगते मद्नाति मन्दाकिनीम् इन्दुं निन्दति कीर्तितेऽपि कलशी पातोऽधिमीर्ष्यायते विश्वेषां नयनोत्सवं वितनुतां विद्यो तथां चन्द्रमाः विख्यातो मदनान्तकेन मुकुटी मध्ये च सन्मान्यताम् आह किं जातमनेन हाससुषमा आलोक्य कामाक्षि ते कालङ्कीमवलम्बते खलु दशां कल्माषहीनोऽप्यसौ।